अथ श्रीगङ्गोपाख्यानवर्णनम् श्रीनारायण उवाच ध्यानम् च कण्वशाखोक्तम् सर्वपापप्रणाशनम् श्वेतपङ्कजवर्णाभाम् गङ्गाम् पापप्रणाशिनी कृष्णविग्रहसम्भूताम् कृष्णतुल्याम् पराम् सतीम् वह्निशुद्धांशुकाधानाम् रत्नभूषणभूषिताम् शरत्पूर्णेन्दुशतको मृष्टशोभाकराम् पराम् ईषद्धास्य प्रसन्नास्याम् शश्वत् सुस्थिरयौवनाम् िशाता सत्सौभाग्य सन्वता बिभ्रतीं कवरी भारम मलती मल्यसंयुता सिंदूरबिंदुल साधम चंदन बिंदु कस्तूरी पत्रक गंडे नानाचित्रसमन्विता पक्वबिम्बविनिन्द्याच्छार्वोष्ठपुटमुत्तमम् मुक्ता पङ्क्तिप्रभामुष्टदन्तपङ्क्तिमनोरमम् सुचारुवक्त्रनयनम् सकटाक्षं मनोहरम् कठिनम् श्रीफलाकारम् स्तनयुग्मं च बिभ्रतीम् बृहच्छ्रोणीं सुकठिनाम् रम्भास्तम्भविनिन्दिताम् स्थलपद्मप्रभामुष्ट वरम् रत्नपादुकसंयुक्तम् कुङ्कुमाक्तं स यावकम् देवेन्द्रमौलिमन्दारमकरन्दकणारुणम् सुरसिद्धमुनीन्द्रैश्च दत्तार्घ्य संयुतं सदा तपस्विमौलिनिकरभ्रमरश्रेणिसंयुतम् मुक्तिप्रदं मुमुक्षूणाम् कामिनां सर्वभोगदम् वराम्बरेण्याम्बरदाम् भक्तानुग्रहकारिणीम् श्रीविष्णोः पददात्रीं च भजे विष्णुपदीम् सतीम् इत्यनेनैव ध्यानेन ध्यात्वा त्रिपथगाम् शुभाम् दत्त्वा सम्पूजयेद्ब्रह्मन् उपचाराणि षोडश आसनं पाद्यमर्घ्यं च स्नानीयम् चानुलेपनम् धूपदीपं च नैवेद्यम् ताम्बूलं शीतलं जलं वसनं भूषणं माल्यं गन्धमाचमनीयकम् मनोहरं सुतल्पं च देयान्येतानि षोडश दत्त्वा भक्त्या च प्रणमेत् संस्तूय सम्पुटाञ्जलिः सम्पूज्यैवम् प्रकारेण सोऽश्वमेधफलं लभेत् नारद उवाच श्रोतुमिच्छामि देवेश लक्ष्मीकान्तजगत्पते स्तोत्रं पापघ्नम् पुण्यकारकम् श्रीनारायण उवाच शृणुनारद वक्ष्यामि पापघ्नं पुण्यकारकम् शिवसङ्गीतसम्मुग्ध श्रीकृष्णाङ्गसमुद्भवाम् राधाङ्गद्रवसंयुक्तां तां गङ्गां प्रणमाम्यहम् यज्जन्मसृष्टेरादौ च गोलोके रासमण्डले सन्निधाने शङ्करस्य तां गङ्गां प्रणमाम्यहम् गोपैर्गोपीभिराकिरणे शुभे राधामहोत्सवे कार्तिकीपूर्णिमायां च गङ्गां प्रणमाम्यहम् कोटियोजनविस्तीर्णा दैर्घ्ये लक्षगुणा ततः समावृताया गोलोके तां गङ्गां प्रणमाम्यहम् षष्टिलक्षयोजनाया ततो दैर्घ्ये चतुर्गुणा समावृताया वैकुण्ठे ताम् गङ्गाम् प्रणमाम्यहम् त्रिंशल्लक्षयोजनाया दैर्घ्ये चतुर्गुणा ततः आवृता शिवलोके या ताम् गङ्गाम् प्रणमाम्यहम् लक्षयोजनविस्तीर्णा दैर्घ्ये सप्तगुणाततः आवृता ध्रुवलोकेया तां गङ्गां प्रणमाम्यहम् लक्षयोजनविस्तीर्णा दैर्घ्ये पञ्चगुणाततः आवृता चन्द्रलोकेया गङ्गां प्रणमाम्यहम् षष्टिसहस्रयोजनाया दैर्घ्ये दशगुणाततः आवृता सूर्यलोके या तां गङ्गां प्रणमाम्यहम् लक्षयोजनविस्तीर्णा दैर्घ्ये पञ्चगुणाततः आवृता तो लोक गंगां प्रणमाह सहस्रयोजना दैर्घ्ये दश गुणात आवृता जनलोकयांगा प्रणमा दशलक्षयोजनाया दैर्घ्ये पञ्चगुणाततः आवृतायामहर्लोके तां गङ्गां प्रणमाम्यहम् सहस्रयोजनाया मा दैर्घ्ये शतगुणाततः आवृताया च कैलासे तां गङ्गां प्रणमाम्यहम् शतयोजनविस्तीर्णा दैर्घ्ये दशगुणा ततः मन्दाकिनीयेन्द्रलोके तां गङ्गां प्रणमाम्यहम् पाताले च भोगवती विस्तीर्णा दशयोजना ततो दशगुणादैर्घ्येताम् गङ्गाम् प्रणमाम्यहम् क्रोशैकमात्रविस्तीर्णा ततः क्षीणा च कुत्रचित् क्षितौ चालकनन्दाया ताम् गङ्गाम् प्रणमाम्यहम् सत्येया क्षीरवर्णा च त्रेतायामिन्दुसन्निभा द्वापरे चन्दनाभाया ताम् गङ्गाम् प्रणमाम्यहम् जलप्रभाकलौया च नान्यत्र पृथिवीतले स्वर्गे च नित्यम् क्षीराभा ताम् गङ्गाम् प्रणमाम्यहम् यत्तो यकणिकास्पर्शे ज्ञानसंभवः ज्ञानसम्भवः पापं कोटि कोटिजन्मार्जितम् दहेत् इत्येवम् कथिता ब्रह्मन् गङ्गापद्यैकविंशतिः स्तोत्ररूपं च परमम् पघ्नं पुण्यजीवनम् नित्यं यो हि पठेद्भक्त्या सम्पूज्य च सुरेश्वरीं सोश्वमेधफलं नित्यं लभते नात्र संशयः अपुत्रो लभते पुत्रम् भार्याहीनो लभेत्स्त्रियम् रोगात् प्रमुच्यते रोगी बन्धान्मुक्तो भवेद्ध्रुवम् अस्पष्टचीर्तिः सुयशा मूर्खो भवति पण्डितः यः पठेत्प्रातरुत्थाय गङ्गास्तोत्रमिदम् शुभम् शुभम् भवेत् च दुःस्वप्ने गङ्गास्नानफलम् लभेत् श्रीनारायण उवाच स्तोत्रेणानेन गङ्गाम् च स्तुत्वा चैव भगीरथ जगामताम् गृहीत्वा च यत्र नष्टाश्च सागराः वैकुण्ठं ते गङ्गाया स्पर्शवायुना भगीरथेन सा नीता तेन भागीरथी स्मृता इत्येवम् कथितम् सर्वम् गङ्गोपाख्यानमुत्तमम् पुण्यदम् मोक्षदम् सारम् किम् भूयः श्रोतुमिच्छसि नारद उच कथम गंगा त्रिपथगा जाता भुवन पावनी कुत्र वाकेन विधिना तत्सर्व बद मे प्रभो त्रस्थाश्च जना ये ये ते चक्रुरुत्तम एक तत्सर्व तो कृत्वा वक्तुमिहार्हसि नारायणोवाच कार्तिक्यां पूर्णिमायां तु राधायाः सुमहोत्सवः कृष्णः सम्पूज्यतां राधामुवास रासमण्डले कृष्णेन पूजितां सा तु सम्पूज्य दृष्टमानसाः ऊषुर्ब्रह्मादयः सर्वे ऋषयः शौनकादयः एतस्मिन्नन्तरे कृष्णसङ्गीता च सरस्वती जगौ सुन्दरतालेन वीणया च मनोहरम् तुष्टो ब्रह्माददौ तस्यै रत्नेन्द्रसारहारकम् शिवो मणीन्द्रसारं तु सर्वब्रह्माण्डदुर्लभम् कृष्णहा कौस्तुभरत्नम् च वरम् अमूल्यरत्ननिर्माणं हारसारं च राधिका नारायणश्च भगवान् ददौ मालां मनोहराम् अमूल्यरत्ननिर्माणम् लक्ष्मीः कनककुण्डलम् विष्णुमायाभगवती मूलप्रकृतिरीश्वरी दुर्गा नारायणीशाना ब्रह्मभक्तिं सुदुर्लभाम् धर्मबुद्धिं च धर्मश्च यशश्च विपुलं भवे बह्नि शुद्धांशुकम् बह्निर्वायुश्च मणिनुपुरान् एतस्मिन्नन्तरे शम्भुर्ब्रह्मणा प्रेरितो मुहुः जगौ श्रीकृष्णसङ्गीतम् ससोल्लाससमन्वितम् मूर्च्छाम् प्रापुः सुराः सर्वे चित्रपुत्तलिका यथा कष्टेन चेतनाम् प्राप्य ददृशूरासमण्डले स्थलं सर्वं जलाकीर्णम् राधाकृष्णविहीनकम् अच्युच्चैरुरुदुः सर्वे गोपा गोप्यः सुरा द्विजाः ध्यानेन ब्रह्मा बुबुधे सर्वं तीर्थमभीप्सितम् गतश्च राधया सार्धं श्रीकृष्णो द्रवतामिति ततो ब्रह्मादयः सर्वे ष्टुभुः परमेश्वरम् स्वमूर्तिं दर्शय विभो वाञ्छितम् वरमेव नः एतस्मिन्नन्तरे तत्र वाग्बभूवा शरीरिणी तामेव शुश्रुभुः सर्वे सुव्यक्ताम् मधुरान्विताम् सर्वात्माहमियं शक्तिर्भक्तानुग्रहविग्रहा ममाप्यस्याश्च देहेन कर्तव्यं च किमावयोः मनवो मानवाः सर्वे मुनयश्चैव वैष्णवाः मन्मन्त्रपूता माम् द्रष्टुमागमिष्यन्ति मत्पदम् मूर्तिम् द्रष्टुम् च सुव्यक्ताम् यदीच्छत सुरेश्वराः करोतु शम्भुस्तत्रैवम् मदीयम् वाक्यपालनम् स्वयम् विधातस्त्वम् ब्रह्मन्नाज्ञाम् कुरु जगद्गुरुम् कर्तुम् शास्त्रविशेषम् च वेदाङ्गम् सुमनोहरम् अपूर्वमन्त्रनिकरैः सर्वाभीष्टफलप्रदैः स्तोत्रैश्च निकरैर्ध्यानैर्युतम् पूजाविधिक्रमैः मन्मन्त्रकवचस्तोत्रम् कृत्वा यत्नेन गोपनम् भवन्ति विमुखायेन जना मां तत्करिष्यति सहस्रेषु शतेष्वेको मन्मन्त्रोपासको भवेत् जनामन्मन्त्रपूताश्च गमिष्यन्ति च मत्पदम् अन्यथा न भविष्यन्ति सर्वे गोलों कवासीना हा भविता सर्वं ब्रह्मांडं चैव ब्रह्मना जनाहा पञ्च प्रकारास्त्य सृष्टुं भवे भवे पृथ्वी वासीना हा केचित् केचित् स्वर्ग निवासीना इदं कर्तुं महादेवः करोति देवसंसदि प्रतिज्ञां सुदृढां सद्य स्ततो मूर्तिं च द्रक्ष्यति इत्येवमुक्त्वा गगने बिररामसनातनः तच्छ्रुत्वा जगतां धाता तमुवाच शिवं मुदा ब्रह्मणो वचनं श्रुत्वा ज्ञानेशो ज्ञानिनाम्बरः गङ्गातोऽयं करे कृत्वा स्वीकारं च चकारसः संयुक्तं विष्णुमायाया मन्त्रौघैः शास्त्रमुत्तमम् वेदसारं करिष्यामि प्रति पालायंगा तोयमुपस्पृश्य मिथ्या यदि या च यावद्वै सालसूत्र वयः इत्युक्ते शंकरे ब्रह्मन् गोलोके सुर आविर्बभूवः श्रीकृष्णो राधया सहितस्ततः तं सुदृष्ट्वा च संहृष्टास्तुष्टुभुः पुरुषोत्तमम् परमानन्दपूर्णाश्च चक्रुश्च पुनरुत्सवम् कालेन शम्भुर्भगवान् मुक्तिदीपं चकारसः कथित सर्व सुगोप्य सुदुर्लभम च द्रवूप सा गंगा गोलोकसंभवा संभूता भुक्ति मुक्ति स्थाने, स्थाने स्थापिता सा परमात्मना कृष्णस्वरूपा परमा, परमा सर्वब्रह्मांड कृष्णस्व्रह्मांडपूजिता श्रीमद्देवी भागवते महापुराणे नवमस्कंधे द्वादश्याय